सुन्दरकाण्डप्रथमसर्गः समुद्रुलङ्घनं ततो रावणनीताय सीताय शत्रुकर्षणः येष प्रथमन्वेष्टं चरणाचरिते पतिः दुष्करं निष्पतिद्वन्द्वं चिकीर्ष नमस्कार मवानरह समुद्र दग्र ग्रीव भगवान पतिरिवा भवो अधवई दूर्यवर्णेशु स्याध्यलेषु महाबलः धीरः सलीलकल्पे विजय चारयुधासुकम् द्विजान बिता संबंधी मानुरसा पाद पार हरन मृगांश सुबाहोर्निग्न स्पवृद्ध केशरी नीलोहित मंजिष्ट पत्रवर्ण सीता हितैश्चितैर्धातुभिः समलङ्कृतं कामरूपी विराविष्टमभीश्च सपरिष्यदै यक्षकिन्नरगन्धर्वै देवकल्पैश्च पन्नघैः स तस्य गिरिपर्यस्य तले नागवरायते तिष्ठ वरस्तत हृदे नाग इवा भवसूर्याय महेन्द्राय पवनाय स्वयं भुवे भूतेश्चाञ्जलिं कृत्वा चकारगमने मतिम् अञ्जलिं प्राङ्मुखः कृत्वा पवनायात्मयोनयो ततोभिव हृद्ये गन्तुं दक्षिणो दक्षिणा दिशं प्लवङ्ग प्रवर्तये धृश्च प्लवने कृतनिश्चयः ववृद्धे रामवृद्धृध्यं समुद्र इव पर्वशो निष्प्रमाणशरीरसन् लीलङ्घयुषरर्णवं बाहूप्यां पीडयामास चरणाभ्यां च पर्वतम्